तस्मारंगमामवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः। ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। पूर्णाहुति द्रव्याधिष्ठान देवताभ्यो नमः वरयालि। स्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। अभिवस्त्रादुवसनान्युधेने सुमुखाः पूजमानः अभिचन्द्रावर्तवेनो हिरण्यार्धशिवान् रथनो देवसोम वस्त्रार्धं पुष्पमालिकान् समर्पयामि। पटुकुचमनंडि। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तादु आयुष्यमग्रियप्रथमं च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतार्थं पुष्पमालिकान् समर्पयामि। गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्गरीषिणीं ईश्वरीगो सर्वभूतानान्त मिहोपक्वये श्रियं श्रीगन्धान् धारयामि। हरिद्रकुङ्कुमलेपनं समर्पयामि। పుష్పాలు సరే గంధమును ఆ పుష్పం మీద కొద్ది గంధము కొంచెం పసుపు కొంచెం కుంకుమ వేసుకోండి. పుష్పమాలికాన్ సమర్పయామి. ఒక పుష్పం మీద పసుపు కుంకుమ గంధం మూడు కలిపి వేసి ఇచ్చేసేయండి. అలంకరణార్థం హరిద్ర కుంకుమలేపన సహిత గంధాంధారయామి. अक्षतैः पुष्पैः पूजयामि। ओम अग्नये नमः। ओम हुतवहाय नमः। ओम हुतासने नमः। ओम कृष्णवत्मने नमः। ओम देवमुखाय नमः। ओम सप्तजिह्वाय नमः। ओम वैश्वानराय नमः। ओम जातवेदसे नमः। चंडीवरदेवताय नमः। पूर्णाहुतिद्रव्याधिष्ठान देवताभ्यो नमः। नानाविध परिमल पत्र पुष्प अक्षतानि समर्पयामि। धूपद्रव्यं समर्पयामि। धूपद्रव्यानि समर्पयामि। धूपद्रव्यानि समर्पयामि। दीपद्रव्यं समर्पयामि। आद्योपहारं समर्पयामि. द्वेषिद्दाం అయ్యా కొంచెం నెయ్యి వేయండి. ఆద్యోపహారం సమర్పయామి. మీరు కూడా కొంచెం వస్తున్నా కొద్దిగా ఆద్యోపహారం చేసేసి कर्पूर नीराजन द्रव्यं समर्पयामि. वैश्वानराज विद्महे लालीलाज धीमहि तन्नो अग्निः प्रचोदयात्. कात्यायनाज विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्. तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्. ईशान सर्व विद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवों. पूर्णाहुति द्रव्याधिष्ठान देवताभ्यो नमः. सुवर्ण दिव्य मंत्र पुष्पांजलिं समर्पयामि. आत्म प्रदक्षिण पूर्वक साष्टांग नमस्कारान् समर्पयामि. क्षत्र चामराज नृत्य वाद्य घोषान् समर्पयामि. అయ్యా అందరూ ఒకసారి నమస్కారం చేసేసుకోండి. అందరూ నమస్కారం చేసుకోండి తల్లి. అలా వచ్చేసేయండి.
अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि वसोर्धाराञ्जुहोति वसोर्मेधारा सदिति वा एषा हूयते घृतस्य वा एनमेषा धारा अमुष्मिन् लोके पिन्वमानोपतिष्ठत आज्येन जुहोति तेजो वा आज्यन् तेजो वसोर्धारा तेजसैवास्मै तेजोवरुन्धे धोकामा वै वसोर्धारा कामानेवावरुन्धे तिस्रस्य मे पंच च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे त्रिविंशतिश्च मे त्रयस्त्रिविंशतिश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे शतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टादशच्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च शुभश्च मूर्धा च व्यष्टियस्यान्त्याजनस्यान्त्यस्य भौवनश्च भुवनश्चाधिपतिश्च स्वाहा नमस्तस्यै नमो नमः सर्वभूतेषु छायारूपेण संस्थिता या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता